अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। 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 अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।
अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।
अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।
अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।
अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।
अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।
अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः।